ॐ श्रीगुरुभ्यो नमः हरिः ओम् अथ ध्यानं पीताम्बरङ्करविराजितशङ्खचक्रकौमोदकीसरसिजङ्करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयम् अष्टादशं दशकं पृथुचरितवर्णनम् जातस्य ध्रुवकुल एव तुङ्गकीर्तेः

सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्यै यन्यरौत्सीत् सम्प्राप्ते हितकथनायतापसौघे मत्तोऽन्यो भुवनपतिर्न निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदशामनायिवे नः तन्नाशात्खलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गेम् त्यक्ताघ्ये परिमथितादथोरुदण्डात् दोर्दण्डे परिमथिते त्वमाविरासीः विख्यातः पृथुरिति तापसोपदिष्टैः सूताद्यैः परिणुतभावि भूरि तेनार्त्या कबलितसम्पदन् धरित्रीम् अक् आक्रान्तान् निजधनुषा समामकार्षीः भूयस्तान् निजकुलमुख्यवत्सयुक्तैः देवाद्यैस्सम समुचितचारुभाजनेषु अन्नादीन्यभिलषितानि यानि तानि स्वच्छन्दं सुरभितनु मदूदुहस्त्वम् मखैस्त्वयित्रिधामन् आरब्धे शततमवाजिमेधयागे स्पर्धालुशतमख एत्य हृत्वाश्वन्तवतनयात् हृत्वाश्ववतनयात्पराजितोऽभूत् देवेन्द्रं मुहुरिति वाजिनं हरन्तं वन्हौतं मुनीवर वन्हौ तं मुनिवरमण्डले जुहूषौ रुन्धाने कमलभवे क्रतो समाप्तौ साक्षात्त्वं स्वयं स्वं तद्दत्तौ वरमुपलभ्य भक्तिमेकां गङ्गान्ते विहितपदः कदापि देव सत्रस्त्वं मुनिवहन्

पृथुवपुरीशसत्वरं मे रोगौ घं प्रशमय वात गेह वासिन् रोघौ रोगौ घं प्रशमय वातगेह वासिन् इति श्रीमन्नारायणीये पृथुचरितवर्णनं नाम अष्टादशं दशकं समाप्तम् ारायणाखिलगुरो भगवन्नमस्ते, भगवन्नमस्ते। अथ श्रीमन्नारायणीयम् अष्टादशं दशकम् पृथुचरितवर्णनं जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिसुतः स वेन नामा तत्तोषव्यथितमतिस्स राजवर्यः त्वत्पादे निहितमनावनङ्गतोऽभूत् पापोऽपिक्षितलपालनायवेणः पौराद्यैरुपनिहितः कठोरवीर्यः सर्वेभ्यो निज बलमेव संप्रशंसन भूचक्रे तव यजनान्यन्यरौत्सीत् संप्राप्ते हितकथनाय तापसौख्ये मत्तोन्यो भुवनपतिर्न कश्चनेति त्वनिंदा वचना परो मोनिष्वराइस्ताई ही शापाग्नाउशल भदाशा मनाइबे न हम तन्नाशात खलजन भीरोकाइ मोनिंद्राइ ही तन्मात्रा चिरा परिरक्षिते तदंगे त्यक्तागे परिमथिता दथोरु धंडात दोर् दंडे परिमथिते त्वमाविरासीहि विख्यात पृथुwidetilde तापसोपदिष्टैहि सूताद्यै परिनुत भावि भूरी वीर्यह बेनात्या बलितं संपदं धरित्री आक्रांतानिज धनुषा समामकार्षीहि भूयस्तानि च कुलमुख्यवत्सयुक्तैः समुचितचारुभाजनेषु अण्णादीन्यभिलषितानि यानि तानि सुरभितनु मदूतु हस्त्वम् आत्मान्यै यजति मकैस्त्वयित्रिधामन् आरब्देशततमवाचिमेध्यागे। मेध्वयागे स्पर्धालुशतमख इत्यनीच वेषः हृत्वाश्वन्तवतनयात् पराजितोऽभूत् देवेन्द्रम् मुहुर्ति हरन्तम् तम् रुन्धाने कमलभवे क्रतो समाप्तौ साक्षात् त्वम् मधुरिपु मैक्षथा स्वयं स्वम् तद्दन्तौ वरमुपलभ्य भक्तिमेकाम् गङ्गान्ते विहितपदः कदापि देव सत्रस्थं मुनिनिवहं हितानि शंसन् ऐक्षिष्ठाः सनकमुखान् मुनीन् पुरस्तात् विज्ञानं सनकमुखोदितन्दधानः स्वात्मानं स्वयमगमो वनान्तसेवी तत्तादृक् पृथुवपुरीश सत्वरं मे रोघौघं प्रशमय वातगेहवासिन् इति श्रीमन्नारायणीये ऋतुचरितवर्णनं नाम अष्टादशं दशकम् समाप्तं नारायणाखिलगुरो श्रीमन्नारायणीयम् अष्टम दशम पृथुचरितर्णन जात ध्रुवकुल तुंगकीर्ते अंग से व्यजन सुत सवे नाम तदोष व्यथितमते सराज वर्यदे विहित मना

संप्राप्ते हितकथनाय तापसौघे मत्तो न यो भुवनपतेर कश्चि नीति त्वन्निन्दा वचन परो भुनीश्वरै स्थैहि शापाग्नौ शलभदशामनाय वेनह तन्नाशात् खलजनभीरु सन्न मात्र चिर परिरक्षिते तदंगे त्यक्ताघे परिमथिता तत्वोरु दंडात् दूरदंडे परिमथिते त्वमाविरासीहि विख्यात ऋतुरिति तापसोपदिष्टैहि सूताद्यै परिणत भाविภูरि वीर्यः

तद्दत्तौ वरमुपलभ्य भक्तिमेकां गङ्गान्ते विहितपदः कदापि देव सत्रस्थं मुनिवहं हितानिशंसन् ऐक्षिष्ट ऐक्षिष्टः सनकमुखान् मुनीन् पुरस्तात् विज्ञानं शनकमुखोदितन्दः स्वात्मानं स्वयं वनान्तसेवी वनांतसेवी वपुरीश सत्वरं मे रोगौघं प्रशमय वातगेहवासिन् इति श्रीमन्नारायणीये पृथुचरितवर्णनं नाम अष्टादशं दशकं समाप्तम् नारायणा किल गुरो भगवन्नमस्ते नारायणा किल भगवन अथ श्रीमन्नारायणीयम् अष्टादशं दशकं पृथुचरितवर्णनम् जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिसुतः स वेन नामा तद्दोषौ व्यथितमतिः स राजवर्यः त्वत्पादे निहितमनावनम् गतोऽभूत् पापोऽपिक्षितितलपालनाय पौराध्यैरुपनिहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे सम्प्राप्ते हितकथनाय तापसौघे भुवनपतिर्न त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदशामनायि वेनक तन्नाशात्खलजनु भीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताघे परिमथितात अधोरुरण्डात् दोर दंडे परिमथिते त्वमाविराशीह विख्यात प्रतुरित तापसोपदैष्ठैः सूताद्यै परिनुत भावि भूरि वीर्यका वेनार्त्याक बलित संपदं धरित्री आक्रांतान् निज धनुषा भो यस्ता निज कुल मुख्य वत्स युक्तै देवाद्ये समुचित चारु भाजनेषु अन्नादीन्य भिलशितानियानि ताने स्वच्छंदं सुरभितं मदूदुगस्वम आत्मनयजति मखैस्वयितृधामन आरब्धे शततमवाजिमेधयागे स्पर्धालुशतमख एत्य नीच वेषख कृत्वाश्वन्तवतनयात् पराजितोऽभूत् देवेन्द्रम् मुहुरिति वाजिनम् करन्तम् वह्नौ मुनिवरमण्डले जुहूषौ रुन्धाने कमलभवे क्रतो समाप्तौ साक्षात् त्वम् मधुरिपुमैक्षिता स्वयं स्वम् तत्तौ वरमुपलभ्य भक्तिमेकां गङ्गान्ते विहितपद कदापि देव सत्रस्थं मुनिबं गितानिशंसन् ऐक्षिष्ठा सनकमुखान् मुनीन् पुरस्तात् विज्ञानं सनकमुखोदितन् दधानक स्वात्मानं स्वयमगमो वनान्तसेवी पृथुवपुरीश सत्वरं मे रोगौघं प्रशमय वातगेगवासिन् इति श्रीमन्नारायणीये पृथुचरितवर्णनन्नाम अष्टादशम् दशकम् समाप्तम् नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन् नमस्ते अथ श्रीमन्नारायणीयम् अष्टादशं दशकम् पृथुचरितवर्णनम् जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिसुतः सवेण राम तद्दोषौ व्यथितमतिः स राजवर्यः तत्पादे निहितमनावनङ्गतोऽभूत् पापोऽपिक्षितलपालनाय वेनः पौराद्यैरुपनिहितकठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्यरौक्सी सम्प्राप्ते हितकथनाय तापसौघे तोन्यो भुवनपतिर्न कश्चनेति त्वन्निन्दावचन परो मुनीश्वरैस्तैः शापाग्नौ शलभदशामनायै नः तन्नाशाखलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ता घे परिमथिता कथोर्दण्डा दोर्दण् परिमथिते त्वमाविरासिः विख्यातौ पृथुरिति तापसोपदिष्टैः सूताद्यै परिनुतभावि भूरि वीर्यः वेनाद्या संपदं धरित्रीम् आक्रान्तानि च धनुषा स मामकाशीः भूयस्तानि च कुलमुख्यवत्सयुक्तैः देवाद्यै समुचितचारुभाजनेषु अन्नादीन्यभिलषितानि त

महाभागिनी यू कैन स्टार्ट अठारह श्रीमन्नारायणीयम अष्टादशम दशकम पृथुचरितवर्णनम् जातस्य ध्रुवकुलयेव तुङ्गकीर्ते हे अंगस्य व्यजनिसुतस्य मेननामा

भूचक्रे तव यजनान्यन्यरौत्सी संप्राप्ते हित तापसौघे मत्तोन्यो भुवनपतिर्न कश्चनेति वेनात्य त्वन्निंदा वचन परो मुनीश्वरैस्तैः शापाग्नौ शलभदशामनाय मेनह तन्नाशाकल जनभीरु कैर्मुनींद्रैः तन्मात्रा चिरपरिरक्षिते तदंगे यक्ताघे परिमथिता गथोरु दोरडंडे परिमथिते गमा विरासीहि अविख्यात पृथुरिति तापसोपदिष्ठैहि सूताद्यै परिनुथा भावि भूरी वीर्यह नेनार्त्याक बलित संपदं धरित्री आक्रांता निज धनुषा समाम कार्षी भूयस्ता निज कुल मुख्य वत्सयुक्त देवाद्य समुचित चारु भाजनेशु स्वच्छंदं सुरभितनु मधुदुहस्त्वं

वह्नौ तं मुनिवरमण्डले जुहूषौ रुन्धाने कमलभवे क्रतो समाप्तौ साक्षात् त्वम् मधुरिपुमैक्षथा स्वयं स्वं तद्दत्तौ वरमुपलभ्य भक्तिमेकां गङ्गान्ते विहितपदः कदापि ते

प्रशम वातगे वासी श्रीमणीए पृथुचरित वर्णन नाम अष्ट दशक नमस्ते गुरो भगवन्नमस्ते नारायणिगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयम् अष्टादशं दशकम् पृथुचरितवर्णनम् जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिसुतः स पादे पादेतमनावन गतोऽभूत् पापोऽपिक्षितलपालनाय वेनः पौरादैरूपिणिहितकठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव भूचक्रे नयन् न्यरौत्सीत् सम्प्राप्ते हितकथनायतापसौघे मत्तोन्यो भुवनपतिर्न कश्च नेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापादौ शलभगदशामनायि वेनह। तन्नाशात्खलजनभीरुकैर्मुग्नीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्वक्ताघे परिमथिता दधोतुरदण्डात् दोर्दण्डे परिमथिते त्वमाविरासीः विख्यातः पृथुरिति तापसोपदिष्टैः सूताद्यै परिमुत् परिणुतभावि भूरिवीर्यः मेनात्याकबलितसम्पदन्धरि धरित्रीम् आक्रान्तां निजधनुषा स भूयस्त्वान्निजकुलमुख्य युक्तैः देवाद्यै समुचितचारुभाजनेषु अन्नादीन्या भज अन्ना अन्नादीन्याभिलषितानि अन्ना अन्ना, अन्ना यानि तानि स्वच्छन्दं सुरभितनुमदुदु हस्व आत्मा यजति मखईस्वय धाम आर शततम वाजिमेधयागे स्पर्धलुशमखत्य नीचवेश्वं तवतनयात्जा पराजितो भूत देवेन्द्रं मुहुरिति वाजिनं हरन्तं वह्नौ तं मुनिवरमण्डले जुहुषौ रुन्धाने कमलभवे क्रतो समाप्तौ साक्षात् त्वं मधुरिपुमैक्षथ स्वयं स्वं तद्दत्तौ वरमुपलभ्य भक्तिमेकाम् गङ्गान्ते विहितपदः कदापि देव सत्रस्थं मुनिनिवहं इतानिशं सन् शनकमुखात् मुनीन् पुरस्तात् विज्ञानं सनकमुखोदिन। दिनदितन्तधानः स्वात्मानं स्वयमगमो वनान्तसेवी तत्तादृक्पृथुबपुरीशसत्वरं मे रोगौघं प्रशमय वातगेह वासिन् इति श्रीमन्नारायणीये पृथुचरितवर्णनं नाम अष्टादशं दशकं समाप्तम् नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन्ते अथ श्रीमन्नारायणीयम् अष्टादशं दशकम् ऋतुचरितवर्णनम् जातस्य धुवकुले एव तुंग कीर्ते हि अंगस्य व्यजनि व्यजनी सुतस्स वीणा व्यतिथ मतिस्स राजवर्यह वत्पादे निहित मनावनंगतो भूत पापोऽपिक्षिति तलपालनाय वेणः पौरार्ध्यैरुपनिहितकठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यन्य रौची सम्प्राप्ते हितकथनाय ताबसौखे मत्तो नो भुवनपतिर्न कश्च नेति त्वन्निन्दा वचनपरो मुनीश्वरैस्तैः शापात् नौ शलभद श्यामनायि वेनः तन्नाशात्खलजनभिरुकैरुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे ्यक्ताघे परिमथितादथोरुदण्डात् दोर्दण्डे परिमथिते त्वमाविरासीः विख्यात पृथुरिति ताभसोपदिष्टैः सूतात्यैः परिणुतभावि भूरि वीर्यः कबलितसम्पदन् दरिद्रीम् आक्रान्तान् निज धनुषा समामकार्षीः भूयस्तान् निजकुलमुख्यवत्तयुक्तैः देवाद्यै समुचितचारुभाजनीषु अन्नादीन्यभिलषितानि यानि तानि स्वच्छन्दम् सुरभितनुमधुदुहस्त्वम् आत्मन यजति मखै आरब्धे आर शततम वाचि मेधयागे स्पर्तालुशतमे नीचवेशवतनया पराजिभू तो देंद्र मुहुरी वाजि हर तम वन्हौतम मुनिवर मंडली जुहुसौ रुंधानि कमल भवे कृतो समाप्तौ साक्षात् तद्दत्तौ वरमुपलभ्य भक्तिमेकां गंगान्ते विकितपदः कदापि देव तत्रस्थं मुनि हितानि शमसं ऐच्छड् सनात मुखा पुरस्तात् विज्ञानं सनत मुखोति स्वात्मानं स्वयं गमू वनात् सीवी तत्ताद्र ौ गौखम् प्रशमय वातगेहवासिम् इति श्रीमन्नारायणीये पृथुचरितवर्णनन्नाम अष्टादशं दशकं समाप्तम् नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन् नमस्ते नाराय अथ अथ श्रीमन्नारायणीयम् अष्टादशं दशकं पृथुचरितवर्णनं जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्य अङ्गस्य व्यजनिसुतः स तत्तोषव्यथितमतिः स राजवर्यग त्वत्पादेवीतमनावनगतो भूत् पापोऽपिक्षितितलपालनायवेण पौराद्यैरुपनिहितः कठोर कठोर वीर्य सर्वेभ्यो निज बालमेव वसं प्रशंसन भूचक्रेता भयचा संप्राप्ते यन्यरावत सीत संप्राप्ते हितकथनाय तापस अवगे मतोन्यो भुवनपतिर निन्दावचना परो मुनीश्वरैस्तैः शापाग्नौ शलभदशामनयि वेन तन्नाशात्खलजन भीरुगैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ता परिमथिता त्यक्ताघे परिमथिता दोर्तण्डाद् दोदण्डे परिमथिते त्वमावि वरासीः विख्यातपृथरिति तापसोपदिष्टैः सूताद्यैः परिणुतभावि भूरि वीर्यः वेनात्याकलितसम्पदन् धरित्रीम् क्रान्तान् निज ध निज धनुषा समाम समाकार्षीः वत्सयुक्तैः देवात्यै समुचितचारुभाजनेषु अन, यानि तानि स्वच्छन्दं सुरभितनामु दूतहस्त्वम् आत्मानै यजति मखैस्त्वयि त्रिधामन् आरब्धे शततमवाजि मेधयागे स्पर्धालुशतमख एत्य नीचवेषग हत्वास् हत्वाश्ववतनयात् पराजितोऽभूत् देवेन्द्रं मुहुर्ति वाजिनन् वाजिनं हरन्तंहनिवरमण्डलजुघूषौ रुन्धाने कमल भवे क्रतो समाप्तौ साक्षात्त्वं मधुरिपुमैक्षधा स्वयं स्वा स्वं तत्तौ वरमुपलभ्य भक्तिमेकां गङ्गां ते विहितपदः कदापि देव सत्रस्थं मुनिवहन् मुनिवहं हितानिशां सन् आए, ऐ ऐक्षिष्ठा सनकमुखान् मुनीन् पुरस्ताद् विज्ञानं सनकमुखो मुखोदितं न स्वात्मानं स्वयमगमो वनान्तसेवी तत्तादृक् पृथुव मे गे, इति श्रीमन्नारायणीये पृथुचरितवर्णनन्नाम अष्टादशं दशकं समाप्तं नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन् नमस्ते unmute. Atha, अन्म्यूट् narayaniyam अथ dashakam अष्टादशं दशकं पृथुचरितवर्णनं जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिसुतः वेणनामा तत्तोषव्यतितमतस्य वि वे राजवर्यः त्वत्पादेतमना पनङ्गतोभूत् पापो भिक्षितलपालनाय वेणः पौराद्यैरुपनिषद कठोरवीर्यः सर्वेभ्यो निज निज सर्वेभ्यो निजबलमेव सम्प्रशंसन् ऊचक्रे तवयजनान्य रौत्सीत् सम्प्राप्ते सौखे मत्तोऽन्यो भुवनपथेर्नकश्च नेते त्वन्निन्दावचनपरो मुनीश्वरस्थैः सशापाग्नौ शलभद श्यामनाय वेणः तन्मात्रा तन्मात्राचिरपरिरक्षिते तदङ्गे त्यक्ताङ्गे परिमथि तादथोर्दण्डात् ओर्दण्डे परिमथिते त्वमाविराशीः विख्यात पृथु ऋतितापसोपदिष्टैः सुदात्यै उपरिणुत परिणुतभावि भूरि वीर्यः पेणाद्याकल बल, कबलत कबलित संपदन धरिद्रे आक्रांता निज निज धनुषा समाम काशी ही भूयस्ता निज कुल मुख्य मुख्य वश्य समुचित चारु न्नादिन्यलषित अभिलषितानि भिलशिता, यानि तानि स्वच्छन्धं सुरभितनो मधूद् अस्त्वम् आत्मानै यजति मकैस्त्वयित्रधामन् आरब्धे शतमव वा, शतमवाजि <coughs> शतमवाजिमेधयागे स्पर्धालुशतमक एतनीचवेष तव दनयात् पराजितो भू देवेन्द्रम् मुकुरितवाजिनम् अरन्तम् पह्नौतम् मुनिवरमण्डले जुहोषौ रुन्धाने कमलभवे रतोसमाप्तौ समाप्तौ साक्षात्त्वम् मधुरिपुमैक्ष तास्त्वयम् त्वं तत्तौ वरमुपलभ्य भक्तिमेकां गङ्गान्ते विहितपथक् कदापि देव तत्र कम मुनि मुनीनि मुनी गीतानि कम कीतानि शम्सन आयचेष्टा सानका मुखास मुनीन पुरस्ता वेग्यानं सानका मुखोधितं स्वात्मानं पैयमागमो वनांतसेवी तद्दत्रक पृथ्वर तद तत्र घृतवपुरीश सत्वरं मे रोगौघं प्रशमयवातकेकवासिन् इति श्रीमन्नारायणीये पृथुचरितवर्णनन्नाम अष्टादशं दशकं समाप्तं नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन नमस्ते अथ श्रीमारायणीय अष्टादशम दशक पृथ्वीचरित वर्णनम जातस्य ध्रुवकुल एव तुंग कीर्ते हे अंगस्य व्यजनिसुतस्य वेन नामा तोष व्यथितमति व्यथितमतिः स राजवर्यः त्वत्पादे विहितमनावनङ्गतोऽभूत् पापोऽक्षितलपालनाय वेनः पौराद्यैरुपनिहितः कठोर वीर सर्वेभ्यो निज प्योने जबल मेवा संप्रशम सं भूतक्रेत वर्जनान्य यन्य रोचित संप्राप्ते हितकथनाय ताप सौगे मतोन्यो तो पनिंदा वचन परो मुनीश्वर शापाग्नौ शल ही शापाग्नो शल्प भय दशामनाइवेन हर तन्ना शात खलजन भीरु कैर मुनींद्रई तन्मात्रा चिर परिरक्षिते तदंगे ताखे परिमथिता दथोरु दंडात् दोर दंडे परिमथिते त्वमाविरासी हि विख्यात पृथुरिति ताप सोप दिश्टैहि सूताद्यश परिणुत भावि भूरि वीर्यह वेनार्त्याक संपदं धरित्रीम आक्रान्त आक्रान्तान् निज धनुषा स भूयस्तान् निजकुलमुख्यवत्सयुक्तैः देवाद्यैः सु देवाद्यैः समुचित अन्नादीनल यानी तछंदम सुरभितूम दूदुहत्व आत्मा यजति मखैस्वितिधाम आरधे शततम वाजिमेधयागे स्पर्धलुशतमखे नीचवेश

तौ वर मुपलभ्य गंगांते विहित पद कदापि देव सत्रस्थं मुनि निवहं हितानि शमसन ऐक्षिष्ठा सनक मुखान मुनीन पुरस्ताद विज्ञानं सनक मुखोदितं दधानः स्वात्मानं स्वयमगमोपनान्तसेवी तत्तादृक्पृथिवपुरीशसत्वरं मे रोगौघं प्रशमय वातगेहवासिन् इति श्रीमन्नारायणीये नाम अष्टादशं दशकं समाप्तं नारायणाखिलगुरो मस्ते नारायणाखिलगुरो भगवन् नमस्ते, भगवन नमस्ते। अथ श्रीमन्नारायणीयम् अष्टादशं दशकम् पृथुचरितवर्णनम् जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिसुतस्य वेननामा तद्दोषव्यतितमतिः राजवर्यः त्वत्पादे निहितमनावनम् गतोऽभूत् पापोऽपिक्षितितलपालनाय वेनः पौराधरुपनिहित कठोर वीर सर्वेभ्यो निज बलमे संशंस भूचक्रे तव यजनासी संप्राप्ते हित कथनाय तापसौे नेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभद शामनायि तन्मात्रा चिरपरिरक्षिते तन्नाशात्खलजनभीरुखैर्मुनीन्द्रैः तन्मात्राचिरपरिरक्षिते तदङ्गे त्यक्ता परिमतिथा तथोरुदण्डात् दूर परिमति परिमतिते त्वमाविरासीहि विख्यात पृथुरिते रीति तापसोपस दृष्टैहि सूताद्यै परिनुत भाविभू भूरी वीर्यह वेनार्त्या खबलिता संपदन धरित्री आक्रान्तां निज धनुषा स मामकाशीः भूयस्थान् निज कुलमुख्यवत्तयुक्तैः समुचितचारुभाजनेषु यानि तानि स्वच्छन्दं सुरभितनु आत्मा मुख स्वैत्रधाम आरब्धे शततम वाजि मेधयागे स्पर्धालुशत मख एत नीच वेश पराजितो भूत देवेन्द्रम मुहुरिति वाजिनम हरंतम वनहौतम मुनिवर मण्डले जुहौषौ कमल भवे क्रतो समाप्तौ साक्षात्वन मधुरीपु मच्चथा स्वयं स्वम तद्दत्तौ वरमुपलभ्य भक्तिमेकां गंगां तेविहित पद कदापि देव स स्थम् सनक हितानिशंसन् ऐक्षिष्टा सनखमुखान् विज्ञानं सनक सनखमुखोदितन् ददानः स्वात्मानं स्वयमगमोवनादसेवी तत्ताधृक्पृतुवपुरीशसत्वरं मे प्रशमय प्रशमयवातगेहवासिन् इति श्रीमन्नारायणीये पृथुचरितवर्णनम् अष्टादशं दशकं समाप्तम् नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन् नमस्ते अथ श्रीमन्नारायणीयम् अष्टादशं दशकं पृथुचरितवर्णनम् जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिसुतस्स वेन नाम तद्दोषव्यथितमतिः राजवर्यः त्वत्पादे निहितमनावनङ्गतो भूत् पापोऽपिक्षितितलपालनाय वेनः पौराद्यैरूपनिहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्यसीत् संप्राप्ते हितकथनायतापसौघे मत्तोन्यो भुवनपतिर्न कश्चनेति त्वन्निन्दावचन परो मुनीश्वरैस्तैः शापाग्नौ शलभदशामनायिवेनः तन्ना शात्कलजन भीरु तन्मात्रा चिर तदंगे त्यक्तागे परिमथिताद थोरु दंडात दोरु दंडे परिमथिते त्वमाविरासी ही विख्यातव प्रिथुरिति सूताद्यै परिनुत भावि भूरी वीर्यह ऋणार्त्या कबलित सम्पदन धरित्री आक्रांता निज धनुषा समामकारषी भूयस्ता निज कुल मुख्य वत्स युक्तेहि देवाद्यै समुचित चारुभाजनेशु अन्नादीन्यभिलिता स्वंदम सुरभित मधुदुहस् आत्मा यजति मखैस्वयत्रिधाम आरधे शततम वाजिमेधयागे स्पर्धुशतमक नीच वेश ृत्वाश्वन्तवतनया पराजितो भूत् देवेन्द्रं मुहुरिति वाजिनं हरन्तं वह्नौ तं मुनिवरमण्डले जुहूषौ रुन्धाने कमलभवे क्रतो समाप्तौ साक्षात् त्वं मधुरिपु मैक्षथा स्वयं स्वं तद्दत्तौ वरमुपलब्ध भय भक्ति मेकाम गंगां दे देवी हितपद कदापि देव सत्रस्थम मुनि निवहम हितानि शमसं ऐक्षिष्टा सनक मुखान मुनीन पुरस्ता विज्ञानं सनक मुखोदितं ददानह स्वात्मानं स्वयं गमो वनांतसेवी ृक् पृथुवपुरीश सत्वरं मे प्रोघौघं प्रशमय वातगेह वासिन् इति श्रीमन्नारायणीये पृथुचरितवर्णनन्नाम अष्टादशं दशकं समाप्तं नारायणाखिलगुरो भगवन् नमस्ते भगवन् नमस्ते श्रीगुरुभ्यो नमः हरिः ओम् अथ श्रीमन्नारायणीयम् अष्टादशं दशकम् पृथुचरितवर्णनम् जातस्य ध्रुवकुल एव तुङ्गकीतेः अङ्गस्य व्यजनिसुतत्स वेन नामा तद्दोषव्यथितमतिः स राजवर्यः त्वत्पादे निहितमनावनङ्गतोपु पापोऽपि क्षितितलपालनाय वेनः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भोचक्रे तव जना न्ययन्यरौची हितकथनाय तापसौखे मत्तोऽन्यो भुवनपति न कश्चनेति स्वनिंदा वजन परो मुनीश्वराइस्ताई ही शापाग नौशल भदशाम नाइवे नहं तन्नाशात खलजन बिरुके मुनि रई ही तन्मात्राचिर परिरक्षिते दंगे त्यक्तागे परिमचिता दथोरुदंडा दौर्दंडे परिमथिते त्वमाविरासी विख्यात पृथुदिति तापसो पदिष्टई सूताज्य परिनुत भाविภูरिवीय वेनात्याकवलित सं धरित्री आक्रान्ता निजधनुषा समाम मामकार्षीः भूयस्तान् निजकुलमुख्यवस्तयुक्तैः देवाद्यैः समुचितचारुफाजनेषु अन्नादीन्यभिलषितानि यानि तानि स्वच्छन्दम् सुरभित नो

वह्नौ तौ मुनिवरमण्डले जुहूषौ रुन्धाने कमलभवे क्रतौ समाप्तौ साक्षात् त्वम् मधुरिपुमैक्षथा स्वयम् स्वम् तद्दत्तौ वरमुपुलब्धभक्तिमेकाम् गङ्गान्ते विहितपदः कदापि देव हितानिशंसिष्ठासनक आच, मुखा मुनी न पुरस्ता विज्ञानम सनक मुखोदित दधान सात्वान स्वयं मग मो वना सेवी तत्ता दृपृथुवपुरीश सवर मे रोगौघं प्रशमय वातगीतवासी इति श्रीमन्नारायणीये पृथुचरितवर्णनन्नाम अष्टादशं दशकं समाप्तं नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन्नमस्ते

पापोपेक्षितलाय पौराध्युपनिहित कठोर वीर सर्वेभ्यो निज बलमे संप्रशंस भूचक्रे तवय भूचक्रेतवयजनान्ययम् न्योत्सी संप्राप्ते हित कथनाय तापसौे मत्न्यो भुवन त्वन्निन्दवचनपरो मुनीश्वरैस्तैः शापज्ञौ शलभदशा मनयि वेन तन्नाशात्खल जन भीरुकैर्मुनित्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताघे परिमथिता दधोरुदण्डा दोदण्डे परिमथिते वामा विराशी विख्यात प्रतिरेते तापस ओपदेश्टाई सूताज्ञेयी परिनुतक भाविभूरी वीर्य संपदम धरित्री आक्रांताम निजधनुषा समामकारशी भूयस्तां निजकुलमुख्य वत्सयुक्तैः देवाद्यै समुचित चारुभाजनेषु अन्नादीन्यभिलिषितानि यानि तानि स्वच्छन्दं सुरभितोनु तनु मधुधु ह्रस्वं आमानं यजति मखैस्त्वयि त्रिधामन् आरब्धे शततम वाजमेघयागे स्पर्धालुशतमक एत्य नीच वेषः कृत्वा स्वं तव तनयात् पराजितो भूत् देवेन्द्रं मुहूर्ति वाजिनं हरन्तं वह्नौ तम् मुनिवरमण्डले जुहूषौ रुंधाने कमल भवे क्रतो समाप्तो साक्षात्वं मधुरिपि मोक्षता स्वयं स्वं तद्दत्तं वरमुपलब्ध्य भक्ति मेकां गंगां देवी हित पद कदापि देवा सन्नस्तं मुनि निवहं हितानि शंसन् ऐश्ष्टा सनक मुखा मुनींस्ताजानम सनक मुखोदिम तथान स्वात्मा स्वयगमो वनासुक्पुरीक्ष सर मे रो गौं प्रशम वात गेह वासी इति श्रीमन्नारायणीये पृथुचरितवर्णनम् नाम अष्टादशं दशकं समाप्तं नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन् नमस्ते अथ श्रीमन्नारायणीयम् अष्टादशं दशकं ऋतुचरितवर्णनम् जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिसुतः नाम तद्दोषौ स राजवर्यः पापो पिक्षिति तल पालनाय वेनह पौराद्ये रूपनिहित कठोरवीत्यह सर्वेभ्यो निज बलमेव संप्रशंसं भूचक्रेतवयजनान्ययन यौत्सित संप्राते कथनाय तापसोगे मत्तोऽन्यो भुवनपतिर्न कश्चनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदशामनायि वेनः तन्नाशात्खलजनभिरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे तक्ताघे परिमथितातथोर दंडा दोर दंडे परिमतिते त्वमाविरासी विख्यातौ पृथुरिति तापसोप दिश्टैहि सूताद्यै परिनुत भावि भूरी वीर्यह वेनात्याग बलित संपदं धरित्री आक्रांत निजनुषा भूयस्तानि काशी कुल मुख्य वत्सुक्त देवादितारुभाजन अन्नादीन्यभिलिता स्वच्छ तानि मधुदुहस्व आत्मा यजति मखस्वय धाम आरब्धे शततमवाजिमेधयागे स्पर्धालुशतमकयेत्यनीच वेषः कृत्वा श्वन्थवतनया पराजितोऽभू देवेन्द्रं मुहुरिति वाजिनं हरन्तं वह् मुनिवरमण्डले जुहुखौ वृन्धारे कमलभवे कृतो समाप्तौ साक्षात्मम् अधुरिपुमैक्षथा स्वयं स्वं दत्तौ वरमुपलभ्य भक्तिमेकां गङ्गान्ते देव सत्रस्थं मुनिवहं हितानि शंसन् ऐचिष्टासनकमुखान् मुनीन् पुरस्तात् विज्ञान सनक मुखोदिधान स्वात् स्वयमगमो वनासी तत्ता धृत्थुवपुरीश सर मे रोजौं प्रशमय वात गेहवासी श्रीमणीये पृथुचरित वर्णन अष्टादशं दशकं समाप्तं आरायनाखिल गुरो भगवन् नमस्ते आरायनाखिल गुरो नमस्ते